अनम्यूट अस्ति भवतां म्यूट अस्ति आचार्य महोदय भवतां म्यूट अस्ति नमो नमः प्रणमामि सर प्रणमामि मम सर्वेषां कृते मम वैफै सम्यक् कार्यं न करोति स्म अत एव पुनः पीजी मध्ये आगतः अस्तु भवतु आं महोदय मङ्गलाचरणं भवेत् आं निवेदयामि महोदय सर्वेभ्यः करोमि अहं। नमः अस्याः 10 कक्षायाः प्रारम्भे अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमतः ज्ञानरञ्जनगङ्गेशमहोदयान् सादरं निवेदयामि। एते महोदयाः बिहारराज्ये कस्मिंश्चित् विद्यालये +2 शिक्षकरूपेण कार्यम् इदानीं कुर्वन्ति। इदानीं मङ्गलाचरणार्थम् अहं निवेदयामि महोदयाः। प्रणमामि सर सर्वेभ्यो नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। शारदा शारदाम्बोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हर वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। धन्यवाद। धन्यवादाः महोदयाः। इदानीं अद्यतन अस्यां 10 कक्षायाम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि महोदयाः। धन्यवादः सम्यक् रूपेण मङ्गलाचरणं कृतं डॉक्टर ज्ञानरञ्जनगङ्गेशेन। अस्य किञ्चित् परिचयं दातुम् इच्छामि। एषः मन्निर्देशने एव शोधकार्यं कृतवान् अस्ति। यदा रांची विश्वविद्यालये 8 महाविद्यालयेषु बीएड शिक्षाशास्त्रकक्षा आरब्धा तदा तत्र साक्षात्कारः यः अभवत् शिक्षकाणां कृते तत्र 80 शिक्षकाणां चयनं जातमासीत्। तत्र एषः प्रथमः आसीत्। 80 मध्ये एषः प्रथमः आसीत्। अत एव रांची कॉलेज मध्ये एषः अध्यक्षरूपेण अपि परन्तु तत् परित्यज्य पितृचरणाः अस्य उक्तवन्तः यत् नहि भवान् गृहे पार्श्वे आगच्छतु एषः गतवान्। अस्तु भवतु। धन्यवाद धन्यवाद प्रणमामि सर। अधुनापि तस्य मनसि बहु प्रतिदिनं प्रायः पश्चात्तापः भवति एव यत् भगवतः कृपया एतादृश गुरोः समीपे आगतवान् तं त्यक्त्वा अत्र पुनः आगतवान्। मनसि बहु क्षोभा भवति सर। अधुनापि भवति सर्वदा भवति। लिखितमपि ललाटे प्रोज्झितुं कः समर्थः। कुत्रापि उत्तमं किमपि अन्यत् भविष्यति इति आशास्महे। अस्तु तर्हि विषयाः भवेयुः। अधुना प्रवृत्ति विषये विवेचनम् आरब्धमासीत्। वृत्तिः प्रवृत्तिश्च वृत्तिः तद् द्वयोः विषये मया उक्तमासीत् यत् द्वयोः मध्ये कथं भेदः अस्ति। तर्हि वस्तुतः कार्यव्यापारः एव उभयत्र अस्ति। परन्तु वृत्तिमध्ये नायकानां यः कार्यव्यापारः भवति सः कीदृशः भवेत् एतदर्थं तर्हि
शृंगार रसान्विते नाटकेषु कीदृशं भवेत्, वीररसादि नाटकेषु कीदृशं भवेत्, पुनश्च अन्येषु रसेषु केन केन प्रकारेण किं किं भवेत्, एतस्मिन् विषये विचारः तत्र आसीत्। प्रवृत्तिमध्ये भवति किं यत् अत्रापि कार्यव्यापारः एव अस्ति, परन्तु केवलं नायकस्य कृते न, अन्येषां कृते अपि अस्ति। पुनः देश वेश भाषा इत्यादि रूपेण तत्र परिवर्तनं जायते। अतएव भाषादृष्ट्या यत् परिवर्तनं जायते तस्यापि विवेचनं प्रवृत्तिमध्ये भवितुमर्हति। अतएव भाषादृष्ट्या ये पाठ्यांशाः भवन्ति, नाटकेषु पाठ्यांशाः एव तु मुख्यरूपेण भवन्ति, ये उच्चार्यन्ते, अर्थात प्रकाशम येषां विषये पूर्वम् उक्तमस्ति यत् सर्वश्राव्यम् अश्राव्यं नियतश्राव्यं च, तर्हि सर्वश्राव्यमेव तु प्रायः भवति। तर्हि सर्वश्राव्ये अपि कीदृशी भाषा भवेत्, नाटकेषु भाषा कीदृशी भवेत्। अत्र एकः प्रश्नः आगच्छति, अरे संस्कृतस्य नाटकमस्ति, संस्कृतं भाषा भवेत्, परन्तु तथा नास्ति। संस्कृत नाटकेष्वपि संस्कृतस्य नाटकम् अस्ति, परन्तु नाटकं किं भवति, लोकवृत्तानुकरणं भवति। तर्हि लोके यदि किञ्चित् प्रदर्शनीयम् अस्ति, तर्हि प्रदर्शनीये विषये आवश्यकं नास्ति यत् सर्वाणि अपि पात्राणि संस्कृतमेव वदेयुः। कानिचन पात्राणि एतादृशानि अपि भविष्यन्ति येषां भाषा संस्कृतं नास्ति, ये संस्कृतं न जानन्ति। तर्हि परन्तु तेषामपि तु आवश्यकता भवति। महाकाव्येषु, काव्येषु, गद्यकाव्येषु तथा संवादः नास्ति, परन्तु अत्र तु संवादः अस्ति। तर्हि एते कथं संस्कृतं वदिष्यन्ति यदि ते संस्कृतं जानन्ति नहीं, ते केवलं ग्राम्यभाषामेव जानन्ति। अतएव संस्कृतनाटकेषु ये नाटककाराः सन्ति ते किञ्चित् भिन्नतया व्यवस्थां कृतवन्तः सन्ति। अस्यैव विवेचनं प्रवृत्तिमध्ये भाषादृष्ट्या भवति। तत्र पाठ्यं तु संस्कृतं नृणाम् अनीचानां कृतात्मनां लिङ्गिनीनां महादेव्या मन्त्रिजा वेश्ययोः क्वचित्। अत्र उक्तमस्ति यत् पाठ्यं तु संस्कृतं, वस्तुतः संस्कृतमेव मुख्यरूपेण पाठ्यम्, अर्थात् सर्वश्राव्यरूपेण ये संवादाः भविष्यन्ति ते प्रायः सर्वे संवादाः संस्कृतेनैव भवेयुः। तत्र उल्लेखः अपि अस्ति के संस्कृतेन वदिष्यन्ति, के अन्य भाषया वदिष्यन्ति, एतस्मिन् विषये। तर्हि पाठ्यं तु संस्कृतं नृणां राज्ञां कृते संस्कृतमेव पाठ्यं भविष्यति। पुनश्च अनीचानां कृतात्मनां श्रेष्ठानां, ये श्रेष्ठ जना उत्तम जना सन्ति तेषां कृते अपि संस्कृतमेव संवादस्य भाषा भविष्यति। पुनश्च अनीचानां, ये निम्नाः न सन्ति, अधमाः न सन्ति, अर्थात् मध्यमाः भवन्ति अथवा उत्तमाः भवन्ति। तर्हि उत्तमाः मध्यमाः राजानश्च एतेषां सर्वेषां कृते संस्कृत भाषा एव संवाद रूपेण भविष्यति नाट्येषु। पुनश्च लिङ्गिनीनां महादेव्या मन्त्रिजा अर्थात मंत्रिणः पुत्री कन्या,
वेश्ययो क्वचित् इत्थं लिङ्गिनी लिङ्गिनी किरातार्जुनीये प्रथमः श्लोकः आगच्छति सवर्णलिङ्गी विदितः समायौ युधिष्ठिरं द्वैतवदे वदे च लिङ्गी प्रायः लिङ्गी इत्यस्य अभिप्रायः भवति ये सन्यासिनः सन्ति तर्हि सन्यासिनः कृते लिङ्गी इति शब्दस्य व्यवहारः आगच्छति तर्हि लिङ्गिनाम् अर्थात् सन्यासिनां महादेवी अपि मन्त्रिजा मन्त्रिणः पुत्री पुनश्च वेश्ययोः क्वचित् क्वचित् अर्थात् कुत्रापि सर्वत्र न एते सर्वे अपि यत्र तत्र संस्कृतं वदेयुः अर्थात् एते सर्वे संस्कृतात्यतिरिक्तम् अन्यामपि भाषां वदेयुः इति अभिप्रायः अत्र परिलक्ष्यते अन्य का भाषा अस्ति प्राकृत भाषा तद्विषये अग्रे उच्यते अर्थात् एते सर्वेपि संस्कृतमेव प्रायः वदेयुः परन्तु आवश्यकतायां सत्याम् अन्यामपि भाषायां ते वदिष्यन्ति पुनः स्त्रीणां तु प्राकृतं प्रायः यतोहि अग्रे उच्यते तत्र मन्त्रिजा अस्ति महादेवी अस्ति वेश्या अस्ति तर्हि एताः तु सर्वाः स्त्रियः सन्ति अतएव स्त्रीणां तु प्राकृतं प्रायः स्त्रीणां प्राकृतमेव भवेत् शौरसैन्यध्यमेषु च पिशाचात्यन्तनीचादौ पैशाचं मागधं तथा अत्र अस्ति किं स्त्रियः याः भवन्ति ताः सर्वाः प्राकृतभाषया संवादं ब्रूयुः शौरसैन्यधमेषु च अत्र स्पष्टता न भवति यत् शौरसेनी प्राकृतं स्त्रियः वदेयुः अथवा अधमेषु शौरसेनी अधम जनेषु वस्तुतः शौरसेनी प्राकृतम् उपरि अस्ति अतएव शौरसेनी स्त्रीणां कृते शौरसेनी एव भवेत् एषः एव विषयः प्रतीयते अधमेषु पिशाचात्यन्तनीचादौ पैशाचं मागधं तथा अन्याः स्त्रियः याः भविष्यन्ति ताः देशानुसारं यस्मिन् देशे या प्राकृत भाषा उच्यते तया ताः व्यवहारं करिष्यन्ति परन्तु ये अधमाः भवन्ति ते पिशाचात्यन्तनीचादौ पैशाचं मागधं तथा पिशाची भाषां पुनश्च मागधीम् अपि ते सामान्याः अधमाः वदेयुः पैशाची प्राकृतं यदस्ति एषा एव पैशाची प्राकृत भाषा एव भूत भाषा अपि उच्यते अस्यां का रचना अस्ति कोऽपि कथिष्यति बहु महत्वपूर्णा एका बड्ढकः अस्ति महोदय गुणाढ्य महोदयस्य बृहत् कथा गुणाढ्यस्य बड्ढकः पैशाची प्राकृत भाषायाम् एव अस्ति परन्तु भट्टकः अधुना न प्राप्यते एतस्मिन् विषये पूर्वमपि विवेचनं जातमस्ति अतएव कथयामि सा एव भाषा भूत भाषा अपि पैशाची पिशाच भूत इत्यादि रूपेण तर्हि भूत भाषा पिशाच भाषा या अस्ति सा भवेत् अधमानां कृते मागधी अस्माकं मागधी अपि तत्रैव अस्ति भवतु यद्देशं नीचपात्रं यत्तद्देशं तस्य भाषितं कार्यतश्चोत्तमादीनां कार्यो भाषा व्यतिक्रमः तर्हि अनेन प्रकारेण ये उत्तमाः जनाः भविष्यन्ति
ते संस्कृत भाषा द्वारा संवादं कुर्युः तत्र ये लिंगिनः भवन्ति अर्थात् सन्यासिनः भवन्ति तेपि संस्कृतं वदेयुः मंत्रिपुत्री वैश्या अर्थात वेश्यादयः अपि तस्मिन् समये ज्ञानिनः आसन् अतएव ते ताः संस्कृतं वदन्ति इति अत्र परिलक्ष्यते। इत्थं महारानी अपि संस्कृतं वदेत् परन्तु अत्र तेषां कृते अस्ति यत् संस्कृतातिरिक्तम् एताः प्राकृतभाषायामपि संवादं वदिष्यन्ति। अतएव अत्र उक्तमस्ति क्वचित् क्वचित् शब्देन ध्यायते यत् संस्कृतातिरिक्तं ताः प्राकृतस्यापि प्रयोगं कर्तुं क्षमा। तर्हि स्त्रीणाम् इत्थं प्राकृतं शौरसेनी पुनश्च अधमेषु च पिशाची अत्यंत नीचादौ पैशाचं मागनं तथा अभवत्। पुनः अग्रे यद्देशं नीचपात्रं तत्तद्देशं तस्य भाषितम्। अत्र स्पष्टता जाता कि यस्मिन् देशे ये जन्म लब्धवन्तः सन्ति तदनुसारं ते भाषायाः प्रयोगं करिष्यन्ति। यथा वयं झारखण्डे स्मः, झारखण्डस्थाः ये भविष्यन्ति ते किं वदिष्यन्ति अधुना ते नागपुरी भाषायाम् अथवा अत्रत्यां भाषाम् आश्रित्य तया संवादं वदिष्यन्ति। अथवा यदि मिथिलायां गच्छामः तर्हि मिथिली भाषा भविष्यति। यथा मगधे वयं गमिष्यामः गही भाषा भविष्यति, भोजपुरी क्षेत्रे भोजपुरी भाषा भविष्यति। अतएव ये अधमा भवन्ति ते देशानुसारं भाषायाः प्रयोगं करिष्यन्ति इति। तर्हि यद्देशं नीचपात्रं यत्तद्देशं तस्य भाषितं तेन तथैव तत्र भाषा भवेत्। अधमपात्राणि अत्र एकं विषयम् अकस्मात् मम मनसि आगतमस्ति तं कथयितुम् इच्छामि। यद्यपि एषः विषयः अहं बहुवारम् उक्तवान् अस्मि यत् भाषा इति भाष्यते या सा भाषा अर्थात या न भाष्यते सा भाषा एव। अतः यदि वयं कथयामः यत् संस्कृत भाषा तर्हि संस्कृत भाषा यदि व्यवहारे अस्ति तदा भाषा अस्ति, अन्यथा भाषा नास्ति। यतोहि भाष्यते या भाषा। एषः शब्दः भाषा शब्दः भिन्न भिन्न समये भिन्न भिन्नम् अर्थं स्वीकृतवान् अस्ति। एषः शब्दः यदा यास्कः निरुक्तं प्रणीतवान् तत्र निरुक्ते सः स्थाने स्थाने लिखति इत्यन्वध्याये इति भाषायाम्। इत्यन्वध्याये अन्वध्याये अर्थात वेदेषु इति भाषायाम् अर्थात वेदेषु एषः शब्दः भवति परंतु भाषायाम् अर्थात संस्कृत भाषायां तस्मिन् समये संस्कृत भाषा परस्परं वार्तालापस्य भाषा आसीत्। अतएव यास्कः यदा कथयति यत् इति भाषायां तर्हि भाषा इत्यस्य अभिप्रायः अभवत् संस्कृतम् इति। राजशेखरः एकादश शतके सः कथयति भाषा या होतु सा होतु, भाषा या भवतु सा भवतु। तर्हि सः भाषा इत्यस्य प्रयोगं करोति परन्तु भाषा इत्यस्य अभिप्रायः तत्र प्राकृत भाषा अस्ति, संस्कृतं नास्ति। पुनः
षोडश सप्तदश शतके एषः तुलसीदासः आगतः षोडश शतके न सः लिखति भाषा निबद्धमति मञ्जुलमातः सः कथयति यत् नाना पुराण निगमागम सम्मतं यत् रामायणे निगदितं क्वचिदन्यतोऽपि तस्मिन् विषये सः कथयति यत् भाषा द्वारा अहं रामायणं निबध्नामि तर्हि भाषा का तत्र संस्कृत भाषा नास्ति तत्र भाषा अवधि व्रत इत्यादि रूपेण अतएव भाषा एकः एव भाषा शब्दः यास्क समये संस्कृतस्य बोधकः शब्दः अस्ति भाषा राजशेखर समये प्राकृतस्य तुलसीदास समये सः भाषा शब्दः अवधि व्रत इत्यादि भाषाणां प्रातिनिध्यं करोति इत्थं स एव भाषा शब्दः अर्थ परिवर्तनं कृतवान् अतएव भाषा अर्थात या भाष्यते सा भाषा अतएव अधुना संस्कृतम् अस्माभिः भाष्यते अतएव एषा भाषा केचन उक्तवन्तः आसन् यत् संस्कृतं मृतभाषा अस्ति मृतं कथम् एषा सर्वदैव जीवनं प्राप्नोति अस्तु भिन्नः विषयः तर्हि अत्र किमस्ति यद्देशं नीचपात्रं यत्तद्देशं तस्य भाषितं कार्यतश्चोत्तमादीनां कार्यो भाषा व्यतिक्रमः परन्तु सर्वेषां यथाक्रमं भाषा भवेत् परन्तु अत्र व्यतिक्रमः अपि भवितुम् अर्हति व्यतिक्रमः भविष्यति अर्थात् राजानः अपि उत्तमाः अपि आवश्यकतायां सत्यां प्राकृतभाषया वदिष्यन्ति यदि कोऽपि एतादृशः अस्ति जनः यः संस्कृतं जानाति एव नहीं तर्हि किं करिष्यति सः तर्हि सः प्राकृतभाषायाः प्रयोगं करिष्यति अस्य उल्लेखः रामायणे अपि आगतः अस्ति सीता भीता भविष्यति यदि वाचं प्रदास्यामि द्विजात्रि संस्कृतम् रावणं मन्यमानां सीता भीता भविष्यति रावणं मन्यमानां मां सीता भीता तत्र सः हनुमान् बहु विद्वान् आसीत् परन्तु सः उक्तवान् यत् संस्कृतेन न वदिष्यामि अहं लोकभाषायां वदिष्यामि तर्हि इत्थम् आवश्यकतायां सत्यां ये उत्तमाः अपि भवन्ति तेपि यदि तथा आवश्यकता भवति तथा प्राकृतभाषायाः प्रयोगं कुर्युः इति अत्र निर्देशः अस्ति तर्हि इत्थं कार्यो भाषा व्यतिक्रमः भवति अग्रे अस्ति यत् केन प्रकारेण संबोधनं कुर्युः संबोधनम् अपि बहु महत्वपूर्णम् अस्ति भगवन्तो वरैर्वाच्या विद्वत् देवर्षिलिङ्गिनः विप्रामात्याग्रजाश्चार्या नटी सूत्र प्रीतिमिथ भगवन्तो वरैः वाच्या वरैः भगवन्तः वाच्या विद्वत् देवर्षिलिङ्गिनः तत्र विद्वज्जनाः देवर्षिणः लिङ्गिनश्च एतेषां कृते भगवन् इति सम्बोधनं भवेत् भगवन् पुनश्च विप्रामात्याग्रजाश्चार्या नटी सूत्रभृतिमिति ते विप्रान् अमात्यान् अग्रजान् च अग्रजः भ्राता तर्हि
विप्रान् अमात्यान् अग्रजान् च जनाः आर्य इति रूपेण संबोधनं कुर्युः। तथैव नटी सूत्रभृति मिथः नटी अपि सूत्रधारश्च द्वयोः परस्परं मिथः मतलब परस्परं नटी सूत्रधारस्य कृते आर्य इति संबोधनं करिष्यति पुनः सूत्रधारः नटी इत्यस्य कृते आर्य इति संबोधनं करिष्यति। इत्थम् एते आर्य इति शब्दस्य व्यवहारं करिष्यन्ति। तर्हि इत्थं भगवन्तो वरैर्वाच्या विद्वत् देवर्षि लिङ्गिनः ये इत्थं श्रेष्ठाः ये सन्ति तेषां कृते संबोधनं किं भवेत् तर्हि भगवन् इति आम भगवन्। तर्हि एतेषु के भविष्यन्ति ये श्रेष्ठाः सन्ति विद्वज्जनाः सन्ति देवाः सन्ति ऋषयः सन्ति लिङ्गिनश्च सन्ति अर्थात् सन्न्यासिनश्च ये सन्ति तान् उपलक्ष्य भगवन् इति शब्दस्य प्रयोगः भवेत्। पुनः विप्र अमात्य अग्रजाः एतेषां कृते आर्य इति शब्दस्य व्यवहारः भवेत्। तथैव नटी सूत्रधारस्य कृते आर्य इति संबोधनं कुर्यात् और पुनश्च सूत्रधारः अपि नटी इत्यस्य कृते आर्य इति शब्दस्य व्यवहारं कुर्यात्। वस्तुतः एते ये विषयाः विवेचिताः सन्ति ते सन्ति नाटककाराणां कृते। नाटककाराः कथं नाटकेषु प्रयोगं करिष्यन्ति इति अस्ति। यथा नाटकेषु प्रयोगः मिलति तथा ये नटाः भवन्ति अभिनेतारः भवन्ति ते अभिनयं कुर्वन्ति। अतएव नाटककाराणां कृते नाट्यकृद्भ्यां कृते एषः निर्देशः अस्ति यत् अनेन प्रकारेण तत्र निर्देशः भवेत्। पुनः रथी सूतेन चायुष्मान् उज्जयी शिष्यात्मजानुजा वत्सेति तातः पूज्योऽपि सुगृहीता विदस्तु तैः। अत्र पुनः अस्ति रथी सूतेन च आयुष्मान्। सूतः यः भवति सारथी यः भवति सः रथी यः भवति तम् उपलक्षीकृत्य किं ब्रूयात् तत्र अस्ति आयुष्मन् इति। इत्थं प्रतीयते यत् सूताः ये भवन्ति स्म ते निश्चयेन वयोवृद्धाः भवन्ति स्म। अतएव ते यद्यपि राजानः राजपुत्राः तत्र उपविष्टाः सन्ति रथेषु परन्तु तान् उद्दिश्य सः भगवन् इत्यादि रूपेण न कथयति सः आयुष्मान् इति कथयति। आयुष्मान् वयं कान् उद्दिश्य प्रायः वदामः ये अस्मत्तः अल्पवयसाः भवन्ति। तर्हि अनेन प्रतीयते यत् सूताः ये भवन्ति स्म सारथिनः ये भवन्ति स्म ते प्रायः विगतवयाः भवन्ति स्म। अस्तु तर्हि रथि सूतेन एषः आसीत् कर्णः सूतपुत्रः आसीत्। सः एकवारं कथयति सूतो वा सूतपुत्रो वा यो वा को वा भवाम्यहम् दैवा यत्तं कुले जन्म मदीया यत्तं तु पौरुषम् अहं कोऽपि वयम्।
सूतेन च आयुष्मान् पूज्यै शिष्यात्मजानुजा तथैव शिष्यान् आत्मजान् अनुजान् च। शिष्यान् प्रति अपि आयुष्मन् इति प्रयोगः भवेत्, आत्मजान् पुत्रान् प्रति अपि, अनुजान् प्रति अपि, ये लघु भ्रातरः सन्ति तान् प्रति अपि आयुष्मान् इति शब्दस्य प्रयोगः भवेत्। वत्सेति तात पूज्योऽपि सुगृहीता विदस्तु तै। वत्स तातः पूज्योऽपि, पूज्य वत्स ये लघु बालकाः भवेयुः तान् प्रति वत्स इति प्रयोगं कुर्यात्, तात इति शब्दस्य प्रयोगं कुर्यात्। पुनः पूज्योऽपि सुगृहीता विदस्तु, पुनश्च सः सुगृहीत नाम इति रूपेणापि तस्य उच्चारणं कुर्यात्, तस्य संबोधनं एषः कुर्यात् इति। तर्हि तात अपि सुगृहीत नामधाम ध्येय इति अनेनापि प्रयोगं सः कर्तुं शक्नोति। अस्तु, इत्थम् अत्र विस्तरेण उल्लेखः अस्ति यत् केन केन प्रकारेण या पात्राणि यानि भवन्ति तानि पात्राणि परस्परं यदि वार्तालापं करिष्यन्ति नाटकेषु किं भवति, कथोपकथनमेव तु मुख्यतया भवति। तर्हि कथोपकथने द्वयोः त्रयाणां मध्ये चतुर्णां मध्ये वार्तालापः प्रचलति, तर्हि परस्परं ते कथं संबोधनं कुर्युः अस्य विवेचनमस्ति। यथा पाश्चात्ये जगति अस्ति यत् सर्वे नामग्रहणं कृत्वा वदन्ति, सर्वेपि प्रायः विदेशेषु किं प्राप्यते यत् सर्वे ये छात्राः भवन्ति तेपि शिक्षकाणां नाम निर्देशं कृत्वा वदन्ति। अत्रापि बहवः एतादृशाः शिक्षकाः अपि भवन्ति ये अन्धानुकरणं कर्तुं प्रयतन्ते, पुनश्च कथयन्ति छात्रान् प्रति यत् नै मह्यं नाम निर्देशं कृत्वा वदतु। एषा परंपरा अस्माकं देशस्य नास्ति। अस्माकं देशस्य या परंपरा अस्ति सा अत्र उच्यते यत् केन प्रकारेण संबोधनं भवेत् इति। तर्हि इत्थम् अभवत्। पुनः भावोनुगेन सूत्री च मार्सेत् तेन भी सोपि च। अनुग अनु पश्चात् गच्छति इति अनुग। तर्हि अनुगेन भावः सूत्री च सूत्रधारः यः भवति सः सूत्रं धारयति, अतएव सूत्री अपि कथ्यते च भावः। अर्थात सूत्रधारः अपि अनुगस्य कृते। एषा नाटकेषु एकं पात्रम् आगच्छति, तस्य नाम अस्ति पारिपार्श्विकः। पारिपार्श्विकः अर्थात तस्य नाम्ना प्रतीयते यत् सः निकटस्थः भवति। तर्हि सूत्रधारस्य निकटस्थः यः भवति सः पारिपार्श्विकः उच्यते। स एव अत्र दशरूपकारेण अनुगः इति उक्तः अस्ति। तर्हि परस्परं द्वौ अपि अर्थात पारिपार्श्विकः सूत्रधारस्य कृते किं वदेत्, सूत्रधारश्च पारिपार्श्विकस्य कृते किं संबोधनं कुर्यात्। तर्हि तत्र अस्ति यत् भाव इति शब्दस्य सः प्रयोगं कुर्यात्। तथैव सूत्री च मार्सेत् तेतेन सोपि च। अथवा मारिस शब्दस्य प्रयोगः आगच्छति। इत्थं मारिस इत्यस्यापि अथवा मार्स इत्यस्यापि सः प्रयोगं कुर्यात्। इत्थं
भाव इति शब्दस्य प्रयोगं संबोधनरूपेण कुर्यात् अथवा मार्स मारिस इत्यस्यापि प्रयोगः परस्पर पारिपार्श्विक सूत्रधारो कुर्वीत। तर्हि इत्थं भाव अपि मार्स अपि अथवा मार्स इत्यस्य स्थाने मारिस अपि नाटिकेषु प्राप्यते। अस्तु, पुनः देवः स्वामीति निपत्तिर्भृत्यैर्भट्टेति चाधमैः। देवः स्वामीति निपतिः भृत्यैः भट्टेति चाधमैः। ये भृत्या भविष्यन्ति। भृत्या भरण पोषणयोः। तर्हि येषां भरणं पोषणं च अस्माभिः क्रियते ते भवन्ति अस्माकं भृत्याः। अतएव नाटकानां ये नृपतीनां ये भृत्याः भविष्यन्ति तान् प्रति नहीं भृत्याः नृपतिं प्रति किं कथयिष्यन्ति। तर्हि ते नृपतिं प्रति संबोधनं करिष्यन्ति, हे देव, हे स्वामिन्। अतएव तेषां कृते ते देवतुल्याः सन्ति। अतएव ते देव इति शब्देन व्यवहारं कुर्युः अथवा स्वामिन् इति शब्देन व्यवहारं संबोधने कुर्युः। तर्हि देवः स्वामीति निपते भृत्यैर्भट्टेति चाधमैः। ये अधमा सन्ति ते भट्टा भर्ता इत्यस्य प्राकृते भट्टा भविष्यति। भट्टिनी भर्तृणी इत्यस्य भट्टिनी एते प्रयोगाः नाटकेषु मिलन्ति। तर्हि इत्थं ते ये अधमा भविष्यन्ति ते केन प्रकारेण प्रयोगं करिष्यन्ति। तर्हि ते भट्टा अर्थात् भट्टा इत्यस्य यः प्राकृतरूपं भवति तेन तस्य प्रयोगं करिष्यन्ति। इत्थं देवः स्वामीति निपते भृत्यैर्भट्टेति चाधमैः। अधम पात्राणि यानि भवन्ति तानि भट्टा इति रूपेण तस्य प्रयोगं संबोधने करिष्यन्ति। तदनन्तरम् आमन्त्रणीयाः पतिवत् ज्येष्ठमध्याधमैः स्त्रियः। याः स्त्रियः भवन्ति गृहपत्न्यः भवन्ति ताः केन प्रकारेण संबोधने प्रयोगं कुर्युः। तत्र अस्ति किम् आमन्त्रणीयाः पतिवत् ज्येष्ठमध्याधमैः स्त्रियः। अत्र अस्ति किम् यत् या स्त्रियः भवन्ति स्त्री पात्राणि भवन्ति अर्थात् देवी भविष्यति रानी भविष्यति ताः सर्वाः याः सन्ति तान् प्रति ये अन्य जनाः भवन्ति ते कथं संबोधनं कुर्युः अस्य विवेचनमस्ति। तर्हि आमन्त्रणीया अर्थात् उच्चारणं करणीया केन प्रकारेण पतिवत् ज्येष्ठमध्याधमैः स्त्रियः। पतिवत् यथा पत्युः कृते यादृशं संबोधनं भवति तादृशम् एव संबोधनं पत्युः यः पत्नी भवति अर्थात् रानी भविष्यति तासां कृते अपि तथैव प्रयोगः भवेत्। इत्थं पतिवत् ज्येष्ठमध्यमाधमैः स्त्रियः मध्यमैः अधमैः ज्येष्ठैः मध्यमैः अधमैश्च पात्रैः यथा राज्ञां प्रति संबोधनम् अस्ति यथा पूर्वं
उक्तमस्ति यत् कई केन प्रकारेण संबोधनं भवेत् तर्हि तथैव नृपतीनां कृते यथा संबोधनम् अस्ति तथैव संबोधनं नृपतेः पत्नी या भवति तस्याः कृते अपि तथैव संबोधनं भविष्यति। येन संबोधनेन पतिः संबोधितः भवति तेनैव संबोधनेन पत्नी अपि संबोधिता भवेत् इति अत्र निर्देशः अस्ति। तर्हि आमन्त्रणीया पतिवत् ज्येष्ठमध्यादमयी स्त्रिया। पुनः अग्रे अन्याः स्त्रियः केन प्रकारेण संबोधनं कुर्युः एतस्मिन् विषये उक्तमस्ति समाहलेति प्रेस्या च हञ्जे वेश्याज्जुका तथा। समा एकवत् याः सन्ति ताः परस्परं हला इति। अस्य उदाहरणं दृश्यते अभिज्ञानशाकुन्तले प्रारम्भिके एव अङ्के तिस्रः सख्यः आगच्छन्ति अनुसूया प्रियंवदा शकुन्तला च। तर्हि परस्परं यदा वार्तालापं कुर्वन्ति तत्र किं ताः परस्परं हला इति संबोधनं कुर्वन्ति। तर्हि समा हलेत् हला इति समा एकवत् याः सन्ति ताः परस्परं हला इति संबोधनं कुर्युः। प्रेस्या च हज्जे या प्रेष्या भवति प्रेषणीया भवति तस्याः कृते हज्जा इति प्रयोगः भविष्यति। वेश्याज्जुका तथा या वेश्या भवति तस्याः कृते ये तस्य परिजनाः भवन्ति ते ताम् अज्जुका इति कथयिष्यन्ति। अर्थात वेश्यानां ये अनुचरा भविष्यन्ति ते अनुचरा वेश्यायाः कृते संबोधनं किं करिष्यन्ति तेषां कृते निर्देशः अस्ति यत् ते तां वेश्यां प्रति अज्जुका इति संबोधनं कुर्युः। अज्जुका इति संबोधनं कुर्युः। बहुत सूक्ष्म रूपेण कथं केन प्रकारेण के कथं संबोधनं कुर्युः तस्य विवेचनम् अत्र आगच्छति। अस्तु कुट्टिन्यत्तेत्यनुगतैः भुज्याम्बा जरति जनति। अत्र अस्ति यत् याः कुट्टिन्यः भवन्ति कुट्टिनीनामपि प्रयोगः अस्माकं संस्कृत साहित्ये बहु विस्तरेण अस्ति। बहुषु काव्येषु कुट्टिनीनां विवेचनं प्राप्यते। तर्हि कुट्टिनी शब्दः संस्कृतस्य अस्ति। तर्हि कुट्टिन्यन्ते अनुगतैः अनुगताः ये भवन्ति अनुचराः ये भवन्ति ते कुट्टिन्यः कृते कुट्टिनीनां कृते अम्ब इति शब्दस्य प्रयोगं करिष्यन्ति। सामान्यतया अधुना चलचित्रादिषु अथवा अन्येषु नाटकादिषु आधुनिकेषु या वेश्यालयस्य स्वामिन्यः भवन्ति तान् प्रति मौसी इति प्रयोगः प्रायः चलति। ताः एव कुट्टिन्यः अत्र उक्ताः सन्ति। तासां कृते अम्ब इति शब्दस्य मा इति अम्ब इति शब्दस्य प्रयोगः भवेत्। पुनः जरति जनैः या वृद्धाः सन्ति तान् कृते अपि अम्ब इति शब्दस्य प्रयोगः भवेत्। अत्र तु सम्यक् अस्ति यत् वृद्धाः नार्यः याः सन्ति अधुनापि
समाजे ता ता माता रूपेण दादी रूपेण नानी रूपेण प्रयुक्ता भवन्ति। तथैव तत्र तस्मिन्नपि समये आसीत् या वृद्धा भवति स्म तां प्रति अम्ब इति शब्दस्य संबोधनं भवेत्। पुनः अग्रे अस्ति विदूषकेण भवति राज्ञी चेतीति शब्दते। विदूषकेण भवति या रानी भवति या महारानी भवति तां प्रति विदूषकः किं संबोधनं कुर्यात् भवति। पुनः चेतीति शब्दते और यह चेट्यः भवन्ति चेटः दासः चेटी दासी या दास्यः भवन्ति तां प्रति सः केन प्रकारेण संबोधनं कुर्यात् तत्र निर्देशः अस्ति यत् विदूषकः तासां नामग्रहणं कृत्वा उच्चारणं कुर्यात्। अर्थात् यस्याः यत् नाम अस्ति तन्नाम उक्त्वा तासां संबोधनं भवेत् इति। इत्थं विदूषकेन भवति राज्ञी राज्ञी भवति इति रूपेण चेटीति नाम्ना शब्दते तासां नाम यत् अस्ति तथैव तर्हि इत्थं अधुना अस्य प्रकरणस्य समापनं जातमस्ति परन्तु अन्ते एका कारिका अस्ति एकः श्लोकः अस्ति द्वितीय प्रकाशस्य अन्तिमः चेष्टा गुणोदाहृति सत्त्वभावानशेषतो नेत्रिदशा विभिन्नान् को वक्तुमीशो भरतो यो वा न देवा शशिखण्डमौलिः। अत्र एषः धनञ्जयः कथयति यत् इत्थं बहवः विषयाः सन्ति विवेच्याः परन्तु तेषां सर्वेषां विवेचने अहं तु क्षमः नास्मि। तेषां विवेचनं कर्तुं तु क्षमः भरतः भवेत् यः नाट्यशास्त्रस्य प्रणेता अस्ति सः भवेत् अथवा स्वयं शशिखण्डमौली। शशिनः खण्डः मौली रूपेण यस्य मस्तके विराजते सः शङ्करः। तर्हि अन्येषां सर्वेषां विवेचनं कर्तुम् अहं क्षमः नास्मि। तस्य विवेचनं कर्तुम् अथवा नाट्यशास्त्रकारः स्वयं भरतः भवेत् अथवा शंकर सदृशः देवः भवेत् नाहं तत्र समर्थोऽस्मि। तर्हि के ते विषयाः सन्ति एतेषां विवेचनम् उपरितन पंक्तौ अस्ति। के विषयाः सन्ति चेष्टा गुणः उदाहृति सत्व भावान् अशेषतः भावान् नेत्रिदशा विभिन्नान् नेत्र दशा एतेषां सर्वेषां विवेचनं मया कर्तुं न शक्यते। के सन्ति तेषां चेष्टाः पुनश्च गुणाः विनयादयः गुणाः ये भवन्ति संवादः तयोः मध्ये एतेषां मध्ये ये संवाद विषयाः सन्ति सत्वम् अर्थात् सात्विक विषयाः ये सन्ति मनसि सत्वभावनायाः विकासः तेषां पुनः भावस्य भाव विषये पूर्वमुक्तः अस्ति। तर्हि भाव अभाव इति शब्देन हेला हाव इत्यादि
विषयाणामपि विवेचनम् अत्र कर्तुं शक्यते। तर्हि एतेषां पुनः नेतुः याः दशाः भवन्ति भिन्न भिन्न प्रकारेण नायकानां मध्ये याः विविधा दशाः आगच्छन्ति तासां सूक्ष्मतया विवेचने अहं योग्यः नास्मि। अतएव तेषां तु विवेचनं स्वयं आगत्य यदि भरतः कुर्यात् अथवा स्वयं देवादिदेव शिवः कुर्यात् नाहं तत्र सक्षमः अस्मि। अनेन प्रकारेण अत्र द्वितीय प्रकाशे एषः धनञ्जयः विविधानां विषयाणां नायक नायिकादीनां विवेचनं कृतवान्। तदङ्गत्वेन वृत्ति प्रवृत्ति इत्यादीनाम् अपि विवेचनं तेन कृतमस्ति। अस्तु, अद्य एतावदेव। यदि कोऽपि प्रश्नः स्यात् भवेत्। जी महोदय, नमो नमः। रामचल कथय अत्र अज्जुका हज्जे इति शब्दस्य को अर्थः? अज्जुका हज्जे कुट्टनी तु मोसि भवति। यथा उक्तम् आजी इति शब्दः आगतः अस्ति। आजी अज्जुका एताः अपि वस्तुतः विद्यालयेषु बहव्यः भवन्ति स्म। इत्थं तेषां विवेचनम् अस्ति। नाहं तस्मिन् विषये अहमपि न जानामि। एताः सन्ति, तेषां उल्लेखः अत्र आगतः अस्ति। एतेषां विवेचनं भाणादिषु बहु प्राप्यते। नमो नमः महोदय, अहं पप्पू अस्मि। अत्र हज्जे अस्ति वा हञ्जे अस्ति? हञ्जे अस्ति किम्? अत्र तु दृश्यते हञ्जे अस्ति इति। हञ्जे अस्ति, हञ्जे अस्ति, हञ्जे अस्ति, ञ अस्ति, अस्ति। आम्, ञ अस्ति। हञ्जे एव अस्ति। हञ्ज मम ध्याने आसीत् हज्ज इति, अत एव अहं हज्ज इति उक्तवान् आसम्। भवतु, हञ्ज इति अस्ति। अस्तु महोदय। नमो नमः महोदय। भवान् तु स्वयमेव धनञ्जयः अस्ति। इच्छा अस्ति प्रश्नः। शूरसेनी अवधि भाषा प्राकृत भाषा अस्ति। शूरसेन देशस्य शूरसेन प्रदेशस्यैव राजा कः आसीत्? शूरसेन राजा अहं जानामि, इच्छामि भाषा राजा अहं न जानामि, तथापि न। शूरसेन देशस्यैव भाषा शौरिसैनी प्राकृत रूपेण जाता। मम प्रश्नः अस्ति, शूरसेनस्य राजा कः आसीत्? अहं न जानामि। तस्मिन् विषये भाषाविषये कथयिष्यामि। कृष्णेन सह युद्धं जातमासीत्। महोदयः, शूरसेनः स्वयमेव राजा आसीत् इति कंसस्य पिता। जरासन्धः अपि शूरसेनस्यैव आसीत् इति। भवतु, भवतः प्रश्नः कः? शौरसेनी प्राकृत विषये कथयतु धनञ्जय महोदय, कः प्रश्नः? अहं प्रश्नः अस्ति, जैसे शूरसेनी भाषा, उर्दू भाषा, कृति भाषा क्रम मध्ये अहं जानामि, इच्छामि क्रम मध्ये। विषयः भाषा विज्ञानस्य अस्ति। तस्मिन् विषये अहं कथयिष्यामि। अस्य ज्ञानम् अस्ति मत्पार्श्वे, परन्तु अधुना तु एषः
अतः बहु विस्तरेण एतेषां विवेचनं कर्तुं शक्यते यत् केन प्रकारेण वैदिकभाषातः संस्कृतभाषा आगता, संस्कृतभाषातः पुनः पाली भाषा एकता आगता, विविधा प्राकृत भाषा आगता, पुनः प्राकृततः विविधा प्राकृत भाषा सन्ति, तया भाषया अपभ्रंश भाषा आगता, अवहट्ठ भाषा आगता, पुनश्च साम्प्रतिकी भाषा याः सन्ति तासां भाषाणां विवेचनं निर्माणं जातमस्ति। एषा बहु सुदीर्घा परंपरा एषा अस्ति। भाषाविज्ञानदृष्ट्या अस्य विवेचनं करणीयं भवति। अतएव भाषाविज्ञानस्य पुस्तकं पश्यतु, तत्र एते सर्वे विषयाः मिलिष्यन्ति। यथा अर्धमागधी अस्ति, अर्धमागध्या अस्माकं बिहारस्य याः भाषा सन्ति तासाम् उत्पत्तिः अस्ति, तथैव विविधा भाषा सन्ति। प्राकृतस्य वस्तुतः भिन्ने भिन्ने स्थानेषु भिन्न भिन्न दृष्ट्या संस्कृतम् एव लोकभाषा रूपेण यदा आगता तदा सा प्राकृत रूपेण आगता। वस्तुतः केचन तु इत्थमेव अपि कथयन्ति यत् प्रकृत भाषा प्राकृतम्, असंस्कृतं सुसंस्कृतं, संस्कृत पश्चात् संस्कृतम् अस्ति। अतएव केचन इत्थमपि कथयन्ति यत् प्राकृत भाषा एव पूर्वम् आसीत्, तस्यैव संस्कृत रूपं संस्कृतम् आसीत्। एषः अपि सिद्धान्तः अस्ति केषाञ्चन यत् प्राकृतम् एव भाषा पूर्वम् अस्ति, संस्कृतं पश्चात् अस्ति। परन्तु वयं तु संस्कृतम् एव पूर्वं स्वीकुर्मः, तदनन्तरं संस्कृततः प्राकृत भाषा अर्थात विविधा भाषा प्राकृतस्य उत्पन्नाः अभवन्। अस्तु, अन्य कोऽपि प्रश्नः? महोदयः, एतानि यानि उद्धृतानि अद्य, एतानि सर्वाणि किं प्रवृत्तिर्मध्ये आगच्छन्ति वा? हाँ, प्रवृत्ति मध्ये एव वक्तुं शक्यते। यतोहि तत्र भाषायाः भाषा शब्दस्य देश वेश भाषा इत्यादि प्रयोगः अस्ति। अतएव भाषा दृष्ट्या अपि प्रवृत्ति मध्ये एव एते सर्वे विषयाः, अर्थात मूलतः प्रवृत्ति विषये एव एते सर्वे एतेषां प्रयोगः भवितुम् अर्हति इति। अस्तु महोदय। भवतु, शान्तिपाठः भवेत्। आं महोदय। श्रीमन्तः डॉक्टर ज्ञान रंजन गंगेश महोदयाः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांतिः शांतिः शांतिः। प्रणमामि सर। ज्ञानेश महोदय, हरि ओम। ज्ञान रंजन महोदय जी वदतु। भवान् यत्र पंक्ति उक्तवान् आसीत् सीता भीता न भविष्यति, पूर्णं करोतु एकवारं पुनः वदतु। तत्पंक्ति अस्ति, यदि वाचं प्रदास्यामि द्विजात्रिभिः संस्कृतं रावणं मन्यमानां मां सीता भीता भविष्यति इति अस्ति प्रायः श्लोकः। रावणं सीता भीता भविष्यति वाल्मीकि रामायणे उद्धृतो अस्ति, सुन्दरकाण्डे अस्ति। सुन्दरकाण्डे अस्ति। यदा आङ्गुलीक्यं नीत्वा लङ्कादेशं गच्छति आञ्जनेयः, अशोकवाटिकायां सीतायाः सह कस्यां भाषायां वार्तालापं करिष्यामि इति विचिन्त्य आञ्जनेयः चिन्तयति यदि अहं संस्कृते प्रलापं करिष्यामि चेत् सीता रावणं द्विजात्रि, यदि संस्कृतं वदिष्यामि चेत् सीता मां रावणः ज्ञास्यति। अतः हनुमान आञ्जनेयः चिन्तयति कस्यां भाषायाम् अहं
प्रलापं करिष्यामि का भाषा मत् कृते समीचीना भविष्यति एतस्मिन् उपरि अतः प्रथमवारं प्रायः द्विजात्रिः संस्कृतं संस्कृत शब्दस्य प्रयोगः वाल्मीकि रामायणे आगतम् अस्ति एतस्मिन् विषये। पंचवादने अस्य कार्यक्रमस्य आरम्भः जातः। पादोन पंचवादन पर्यन्तम् अहम् आचार्य किशोर कुणालेन सह वार्तालापं कुर्वन् आसम्। यदा अहं कुलपतिः आसम् तस्मिन् समये सः कुलपतिः आसीत्। महावीर मंदिर न्यासस्य महत्वपूर्ण अस्माकम् एका अन्या संस्था अस्ति। यया संस्थया अयोध्यायाम् अधुना प्रतिदिनं तत्र अहमपि सदस्यरूपेण तेन घण्टा प्रतिदिनं निःशुल्कं भोजनं दीयते। प्रायः 1500 जनाः प्रतिदिनं भोजनं कुर्वन्ति निःशुल्कम्। अस्माकं संस्था अस्ति। अस्तु, तर्हि तेन वार्ता अधुना जायमाना आसीत्। सः उक्तवान् यत् तस्य एकं कार्यम् अस्ति, रामायणस्य नूतनं संस्करणं भवेत्। वस्तुतः रामायणस्य बहूनि संस्करणानि सन्ति। गीताप्रेषेणापि एकं संस्करणं स्वीकृतम् अस्ति। दक्षिणेषु किञ्चित् भिन्नम् अस्ति, आन्ध्रप्रदेशे किञ्चित् भिन्नम् अस्ति, अथवा स्थाने स्थाने अपि यत्र तत्र रामायणे किञ्चित् किञ्चित् परिवर्तनं दृश्यते। तर्हि सः उक्तवान् यत् मया अधुना किं कृतमस्ति, यत् इदं कार्यं मम समाप्तमस्ति। तत्र अस्ति किं यत् अहं यत् चिन्तयामि यत् कः पाठः सम्यक् भवेत्। यथा एकः विषयः आगच्छति यत् रामायणे आगच्छति जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। इत्थं यत् वाक्यमस्ति तद् वाक्यं किं वस्तुतः रामायणे अस्ति? अनेके इत्थं कथयन्ति यत् इदं वाक्यं प्रक्षिप्तम् अस्ति। तर्हि अनेन प्रकारेण कुत्र कुत्र के अंशाः प्रक्षिप्ताः सन्ति, सः विस्तरेण एतस्मिन् विषये मया सह 26 निमेषपर्यन्तं वार्तालापं कृतवान्। उक्तवान् च यत् मम इदं कार्यं समाप्तम् अस्ति, अधुना अस्य मुद्रणं कुतः प्रकाशनं भविष्यति इति। तर्हि रामकथा तु अतीव महत्वपूर्णा अस्ति। मत्पार्श्वे अस्ति यत् सम्पूर्णे एशिया महाद्वीपे कोऽपि एतादृशः देशः नास्ति यत्र रामकथा न विराजते। थाईलैंड देशे ये सर्वे राजानः अभवन् ते सर्वे अपि स्वकीयं नाम राम इति उक्तवन्तः। राम प्रथम, राम द्वितीय, राम तृतीय, राम अष्टम, राम दशम, राम द्वादश, इत्थं सर्वेपि राम इति कथयन्ति स्वनाम्ना सह। तर्हि रामदृष्ट्या सम्पूर्णे एशिया महाद्वीपे न्यूनातिन्यूनं विविधाः कथाः प्रचलन्ति। तथैव भारते अपि विविधाः कथाः रामदृष्ट्या सन्ति। तेषां कुत्र किं वास्तविकम् अस्ति, किं न वास्तविकम्, अस्य ज्ञानं तु कोऽपि कर्तुं न समर्थोऽस्ति। परन्तु वाल्मीकि रामायण दृष्ट्या यानि संस्करणानि प्राप्यन्ते तत्र किम् उचितं भवेत्, किं नोचितं भवेत् इति दृष्ट्वा तेन नूतनं कार्यं कृतमस्ति। तस्य प्रकाशनम् अग्रे भविष्यति इति एषः विषयः अधुनैव तेन सह मया वार्तालापे ज्ञातम्। अस्तु, श्वः मिलामः। नमो नमः। नमो नमः आचार्य। नमो नमः महोदय, प्रणमामि। प्रणमामि महोदयः। नमो नमः महोदय।